अस्तु एतत् कथञ्चित् सुप्रभातम् इति कारणेन पुनः भिन्नं किमपि मङ्गलपद्यं नापेक्षितम् इतः एव साक्षात् आरम्भं कुर्मः। अथ श्रीवेङ्कटेश सुप्रभातम्। कौसल्या सुप्रजा राम पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम्। अहं यथा एतस्य गायकाः गायन्ति तथा अहं गातुं न शक्नोमि, अतः सामान्यश्लोकरूपेण अहं वदामि। अस्तु महोदय। अस्तु, अत्र एषः प्रथमश्लोकः वस्तुतः रामायणात् स्वीकृतः। कौसल्या सुप्रजा राम पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम् इति एषः श्लोकः। वस्तुतः सुप्रभातस्तोत्रे वयं पश्यामः एतं श्लोकं, तथापि एषः श्लोकः रामायणात् स्वीकृतः। तत्र अयं कस्मिन् प्रसङ्गे अस्ति एषः श्लोकः इत्युक्ते, यदा रामलक्ष्मणौ विश्वामित्रेण सह वनं गच्छतः राक्षससंहारार्थं, तदा तत्र प्रथमदिने वने सञ्चारं कृत्वा सर्वे श्रान्ताः, विशेषरूपेण रामलक्ष्मणौ, तौ इतोपि बालौ तदानीम् अतीव श्रान्तौ आस्तां, निद्रा कृता ताभ्यां। प्रातः तत्र सन्ध्याकाले सन्ध्यावन्दनं कर्तव्यं, तदर्थं विश्वामित्रः रामं लक्ष्मणं च उत्थापयति। तत्र रामम् उत्थापयति आदौ, तेन सह लक्ष्मणोऽपि उत्तिष्ठति, तत्र रामम् आह्वयति, रामं सम्बोध्य एतं श्लोकं वदति। इत्युक्ते इदानीं सन्ध्यावन्दनं करणीयमस्ति, अतः उत्तिष्ठतु इति। विश्वामित्रस्तु पूर्वमेव उत्थितवान् आसीत्, सः तु तस्य तु तत्र वने सञ्चारं कृत्वा तादृशम् अनुभवमपि सः प्राप्तवान् अस्ति, अतः सः तु तत्र शीघ्रमेव उत्थितवान् आसीत्। अतः रामम् इदानीम् आह्वयति, रामम् उत्थापयति, तदा एतानि पदानि सः तत्र प्रयुङ्क्ते। कौसल्या सुप्रजा राम इति तस्य रामस्य सम्बोधनं कुर्वन् अस्ति। वस्तुतः अत्र इदानीम् इत्युक्ते यत् भगिन्या प्रेषितं तत्र कौसल्या सुप्रजा राम इति पृथक् पृथक् लिखितमस्ति। वस्तुतः एतावदपि एकमेव पदमस्ति, कौसल्या सुप्रजा राम इति एकमेव पदम्। यतोहि तत्र कौसल्या इति पृथक् पदं भवितुं नार्हति। विश्वामित्रः कौसल्यां न सम्बोधयन् अस्ति, अपि तु रामं सम्बोधयन् अस्ति, अतः कौसल्या इति तत्र पृथक् न भवति। पुनः कौसल्या सुप्रजा इत्यपि कौसल्या सुप्रजे इति यदि स्यात् तर्हि तत् पृथक् पदम् इति स्वीकर्तुं शक्येत, सम्बोधनम् इति। प्रजाशब्दः यद्यपि स्त्रीलिङ्गे अस्ति, तथापि अपत्यम् इत्यर्थे, अतः पुत्रः तव पुत्री इत्यस्मिन् अर्थे प्रजा इति शब्दस्य प्रयोगः कर्तुं शक्यते, किन्तु स्त्रीलिङ्गे एव प्रयुज्यते। यदि पुत्रमुद्दिश्यापि तत्पदं प्रयुज्यते, तथापि स्त्रीलिङ्गे एव प्रयुज्यते। अतः तत्र कौसल्या सुप्रजा तत्र रामः, किन्तु अत्र कौसल्या सुप्रजा इति पृथक् यदि स्यात् तर्हि यथा मया उक्तं कौसल्या सुप्रजे इति तत्र सम्बोधने एकारान्तत्वं स्यात् तस्य, किन्तु कौसल्या सुप्रजा राम इत्येव तत्र अस्ति इति कारणेन तद् एकमेव पदम् इति स्वीकरणीयम्। कौसल्या सुप्रजा राम इति एकमेव पदम् इति रामस्य सम्बोधनं करोति। सम्बोध्य वदन्नस्ति, पूर्वा सन्ध्या प्रवर्तते। पूर्वसन्ध्या इत्युक्ते प्रातःकालीना सन्ध्या, इत्युक्ते पूर्वस्यां दिशि सूर्यस्य उदयः भवति इति कारणेन तत्र पूर्वसन्ध्या इत्युच्यते। प्रातःकालीना सन्ध्या इत्यर्थः। अयं सन्ध्याकालः प्रवर्तते इत्युक्ते इदानीम् आरभ्यते, अतः उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम्। दैवम् आह्निकम्, दैवम् आह्निकम् इत्युक्ते देवसम्बन्धि आह्निकम्। आह्निकम् इत्युक्ते तत्र अह्ना निर्वर्त्यम् आह्निकम्
इत्युक्ते दिने यत् कार्यं क्रियते तत् आह्निकम् इति। प्रातराह्निकं, माध्याह्निकं, सायाह्निकम् इत्येवं वदन्ति खलु। प्रातःकाले क्रियमाणम् आह्निकं प्रातराह्निकम् इति। दैवम् इत्युक्ते देवसम्बन्धी तत् इति कारणेन दैवम् आह्निकं कर्तव्यम्। अतः हे नरशार्दूल उत्तिष्ठ इति रामस्य सम्बोधनं कुर्वन् विश्वामित्रः वदति। अतः अयं श्लोकः रामायणात् वस्तुतः स्वीकृतः। अत्र कौसल्या सुप्रजा राम इत्यत्र तत्र समस्तपदानि यानि सन्ति तत्र विग्रहवाक्यं पश्यामः। तत्र कौसल्या सुप्रजा राम इत्यत्र कौसल्यायाः सुप्रजा कौसल्या सुप्रजा कौसल्या सुप्रजा च असौ रामश्च कौसल्या सुप्रजा रामः तस्य सम्बोधनं कौसल्या सुप्रजा राम इति। इति अत्र एतद् एकं पदम्। पूर्वासन्ध्या प्रवर्तते तिष्ठ नरशार्दूल। नरशार्दूल इत्युक्ते नरः शार्दूल इव। अत्र कर्मधारयसमासः अस्ति। कीदृशः कर्मधारयः इत्युक्ते उपमानोत्तरपदकर्मधारयः। तत्र कर्मधारयसमासस्य ये विभागाः सन्ति, ये प्रकाराः सन्ति तत्र उपमानोत्तरपदकर्मधारयः इत्यत्र अन्तर्भवति। नरः शार्दूलः इव, नरशार्दूलः इति। इत्युक्ते तत्र शार्दूलः इति उपमानवाचकः शब्दः, नरः इति उपमेयवाचकः शब्दः। एवञ्च उपमेयवाचकशब्दस्य उपमानवाचकशब्दस्य च एवं रीत्या समासः भवति। अयं कर्मधारयसमासस्य कश्चन प्रभेदः। एवञ्च हे नरशार्दूल उत्तिष्ठ। किमर्थं? दैवम् आह्निकं कर्तव्यम्। देवसम्बन्धि कार्यं यदस्ति तत् कार्यं कर्तव्यम्। अतः उत्तिष्ठ इति। अनन्तरम् एतत् स्पष्टं खलु? कोऽपि सन्देहः अस्ति चेत् अन्ते प्रष्टुं शक्नुवन्ति। एषः सामान्यः अर्थः। अनन्तरम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। पुनः तत्र गोविन्दम् उद्दिश्य इदं वचनम् उच्यते। उत्तिष्ठ उत्तिष्ठ गोविन्द। तत्र समासः कोऽपि नास्ति। उत्तिष्ठ उत्तिष्ठ इति वारद्वयं प्रयुक्तं तावदेव। तत्र सन्धिः कृतः। उत्तिष्ठोत्तिष्ठ इति गुणसन्धिः कृतः तत्र। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज। पुनः तस्यैव गोविन्दस्यैव अन्यनाम्ना सम्बोधनम्। उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। कमलाकान्त इत्यपि तस्य सम्बोधनम्। त्रैलोक्यं मङ्गलं कुरु, त्रयाणामपि लोकानां मङ्गलं कुरु इति। त्रैलोक्यम् इत्युक्ते त्रयाणां लोकानां समाहारः। वस्तुतः त्रयाणां लोकानां समाहारः त्रिलोकी इति भवति। यथा पञ्चानां वटानां समाहारः पञ्चवटी इति भवति, तथैव त्रयाणां लोकानां समाहारः त्रिलोकी इति भवति। त्रिलोकी इत्यत्र द्विगुसमासः अस्ति, किन्तु अत्र त्रैलोक्यम् इति अस्ति। इत्युक्ते त्रिलोकी इति शब्दात् अस्माभिः कश्चन तद्धितप्रत्ययः योजनीयः। कस्मिन् अर्थे इत्युक्ते स्वार्थे एव। प्रत्ययः कः इति चेत् तत्र श्यञ् प्रत्ययः भवति। स्वार्थे श्यञ् प्रत्ययः। तत्र सामान्यतः भावार्थे श्यञ् प्रत्ययः भवति। यथा तत्र ब्राह्मणस्य भावः ब्राह्मण्यं,
एवं तत्र सर्वत्र भवति खलु। उन्नतस्य भावः औन्नत्यं, विशालस्य भावः वैशाल्यम् इतिवत् तत्र भावार्थे सः प्रत्ययः प्रसिद्धः। अत्र स्वार्थे भवति। स्वार्थे इत्युक्ते त्रिलोकी इत्यस्य यः अर्थः स एव अर्थः श्यन् प्रत्ययान्तस्य शब्दस्यापि, त्रैलोक्यम् इत्यस्यापि। इत्युक्ते प्रत्ययस्य योजनेन अर्थे परिवर्तनं किमपि न भवति। पूर्वं यः अर्थः आसीत् स एव अर्थः तिष्ठति प्रत्ययस्य योजनानन्तरमपि। सः एव स्वार्थे प्रत्ययः इति उच्यते। अत्र स्वार्थे श्यन् प्रत्ययः, अतः त्रिलोकी एव त्रैलोक्यम्। इत्युक्ते त्रयः लोकाः इत्यर्थः। तर्हि आदौ तत्र त्रयाणां लोकानां समाहारः त्रिलोकी इति द्विगुसमासः। त्रिलोकी एव त्रैलोक्यम् इति तत् तद्धितान्तं रूपम्। इत्युक्ते त्रयः लोकाः इत्यर्थः आहत्य। इत्युक्ते त्रयाणामपि लोकानां मङ्गलं करोतु, त्रैलोक्यं मङ्गलं कुरु इत्युक्ते त्रैलोक्यं मङ्गलमयं कुरु। अत्र गोविन्दस्यैव विशेषणद्वयं, विशेषणम् इति नास्ति, पर्यायवाचकपदद्वयम्। एकं तु गरुडध्वज इति। गरुडः ध्वजे यस्य सः गरुडध्वजः इति तत्र व्यधिकरणबहुव्रीहिः कर्तव्यः। गरुडः ध्वजे यस्य सः गरुडध्वजः इति। गरुडः तस्य वाहनमपि भवति, तस्य ध्वजेपि गरुडः भवति इति। तथैव शिवः वृषभध्वजः इति उच्यते। तत्र वृषभः तस्य वाहनमपि अस्ति, तस्य ध्वजेपि वृषभः अस्ति। एवञ्च गरुडः ध्वजे यस्य सः गरुडध्वजः, तस्य सम्बोधनं गरुडध्वज इति। उत्तिष्ठ कमलाकान्त। कमला इति यः शब्दः अस्ति, आकारान्तशब्दः, तस्य अर्थः लक्ष्मीः इति। तत्र कमलम् इति पद्मम् इत्यस्मिन् अर्थे, कमलम् इति नपुंसकलिङ्गशब्दः पद्मम् इत्यस्मिन् अर्थे अस्ति, किन्तु कमला इति आकारान्तस्त्रीलिङ्गशब्दः लक्ष्मीः इत्यस्मिन् अर्थे अस्ति। तत्र अमरकोशे अस्ति खलु, लक्ष्मीः पद्मालया, पद्मा कमला, श्रीः हरिप्रिया, इंदिरा, लोकमाता, मा रमा, मंगलदेवता, भार्गवी, लोकजननी, क्षीरसागरकन्यका इत्येवम् एतावन्ति पर्यायपदानि। तत्र पद्मा इत्यपि पदमस्ति। तत्रापि पद्मम् इति नपुंसकलिङ्गशब्दः कमलम् इत्यस्मिन् अर्थे, किन्तु पद्मा इति आकारान्तशब्दः लक्ष्मीः इत्यस्मिन् अर्थे भवति। अतः अत्र कमला इति लक्ष्मीः, कमलायाः कान्तः कमलाकान्तः, तस्य सम्बोधनम् अत्र कमलाकान्त इति। उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु इति गोविन्दम् उत्थापयन् अस्ति। कः? भक्तः। एषः तु अत्र एतस्य सुप्रभातस्यैव श्लोकः, एषः सुप्रभातस्यैव श्लोकः अस्ति। प्रथमश्लोकस्तु रामायणस्य। अनन्तरं मातः समस्तजगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। मातः समस्तजगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते।
तत्र मातः समस्तजगतां तावान् भागः एकः। मधुकैटभारेः वक्षोविहारिणि इति द्वितीयः भागः। मनोहरदिव्यमूर्ते इति तृतीयः भागः। श्रीस्वामिनि इति तृतीयः भागः। श्रितजनप्रियदानशीले इति एकः भागः। एकः भागः इत्युक्ते एकं पदम्। अहम् एकः भागः इति किमर्थं वदामि इत्युक्ते कुत्रचित् एकं पदं न पदद्वयं भवति, किन्तु तावान् एकः भागः। श्रीवेङ्कटेशदयिते इति अग्रिमः भागः। तव सुप्रभातम्। तत्र मातः समस्तजगताम् एतत् इदानीं लक्ष्म्याः सम्बोधनं, लक्ष्म्याः स्तुतिः अत्र क्रियते। समस्तजगतां मातः, समस्तं यत् जगत् अथवा समस्तानि यानि जगन्ति तेषां जगतां मातः, मातः इति सम्बोधनमत्र। यतोहि प्रथमाविभक्तौ माता इति भवति खलु। मातः इति एतस्य शब्दस्य सम्बोधनं भवति। अतः समस्तजगतां हे मातः इति। मधुकैटभारेः वक्षोविहारिणि। मधुकैटभारिः, मधुकैटभयोः अरिः शत्रुः इत्युक्ते तयोः संहर्ता यः विष्णुः अस्ति, तस्य वक्षोविहारिणि, तस्य वक्षसि या विहारं करोति सा। इत्युक्ते लक्ष्मीः विष्णोः वक्षस्थले भवति इति या प्रसिद्धिः अस्ति तदाधारेण एतत् पदम् उक्तम्। एवञ्च मधुकैटभारेः विष्णोः वक्षसि या विहारं करोति सा मधुकैटभारेः वक्षो विहारिणी, तस्याः सम्बोधनम्। मनोहरदिव्यमूर्ते, मनोहरदिव्यमूर्तिः इत्यपि तस्याः सम्बोधनम्। मनोहरञ्च मनोहरा च दिव्या च या मूर्तिः तादृशी अस्ति लक्ष्मीः। अत्र मूर्तिः इत्युक्ते आकृतिः, रूपं, स्वरूपम् इति। इति तत्र वयं तत्पुरुषसमासमपि कर्तुं शक्नुमः। पुरुषसमासः इत्युक्ते तस्य प्रभेदः कर्मधारयः। मनोहरा च दिव्या च मूर्तिः मनोहरदिव्यमूर्तिः इत्युक्ते लक्ष्मीः एव मनोहरदिव्यमूर्तिः इत्यपि वयं स्वीकर्तुं शक्नुमः, अथवा बहुव्रीहिसमासमपि कर्तुं शक्नुमः। मनोहरा च दिव्या च मनोहरदिव्या, मनोहरदिव्या मूर्तिः यस्याः, मूर्तिः इत्युक्ते शरीरम् इत्यर्थः अथवा आकृतिः इत्यर्थः। तर्हि मनोहरा च दिव्या च मनोहरदिव्या, मनोहरदिव्या मूर्तिः यस्याः सा मनोहरदिव्यमूर्तिः, तस्याः सम्बोधनं मनोहरदिव्यमूर्ते इति। तत्र मनोहरा च दिव्या च इत्यत्र मनोहरा च असौ दिव्या च इति कर्मधारयसमासः आदौ कर्तव्यः। अत्र कः कर्मधारयः इत्युक्ते विशेषण उभयपदकर्मधारयः। यतोहि अत्र मनोहरा इत्यपि विशेषणमेव, दिव्या इत्यपि विशेषणमेव, अतः विशेषणोभयपदकर्मधारयः इति स्वीक्रियते। एवञ्च मनोहरा च सा दिव्या च मनोहरदिव्या, मनोहरदिव्या मूर्तिः यस्याः सा मनोहरदिव्यमूर्तिः।
तर्हि तस्याः सम्बोधनं मनोहर दिव्यमूर्ते इति। ततः परं श्रीस्वामिनि, श्रीः च असौ स्वामिनी च, श्रीस्वामिनी, तस्याः सम्बोधनं श्रीस्वामिनि इति। श्रीः इति पुनः तस्याः अपरं नाम एव। स्वामिनी इत्युक्ते तत्र प्रभुः, सर्वेषां जगतां प्रभुः इति कारणेन स्वामिनी, स्वामिनी इति प्रथमान्तं रूपम्, अत्र सम्बोधनम् इति कारणेन स्वामिनी, अतः श्रीस्वामिनि। श्रितजनप्रियदानशीले, श्रिताः ये जनाः सन्ति तेषां प्रियस्य अथवा प्रियाणां दानं शीलं यस्याः। विग्रहवाक्यं तु अस्माभिः क्रमशः करणीयं भवति, पदद्वयं पदद्वयं स्वीकृत्य विग्रहवाक्यं कर्तव्यम्। एषः तु सामान्यार्थः। इत्युक्ते श्रिताः ये जनाः सन्ति तेषां जनानां यत् प्रियं तस्य प्रियस्य दानं यस्याः शीलं, शीलम् इत्युक्ते स्वभावः, इत्युक्ते श्रितेभ्यः जनेभ्यः इष्टानि वस्तूनि दातुं शीलं यस्याः, इत्युक्ते इष्टवस्तूनां दानमेव यस्याः स्वभावः, तादृशी अस्ति श्रितजनप्रियदानशीला। तस्याः सम्बोधनं श्रितजनप्रियदानशीले इति। श्रीवेङ्कटेशदयिते तव सुप्रभातम्। श्रीवेङ्कटेशः, श्रीवेङ्कटेशः इति प्रसिद्धः, सर्वे जानन्ति। तस्य दयिता, दयिता इत्युक्ते प्रिया इत्यर्थः। श्रीवेङ्कटेशस्य दयिता श्रीवेङ्कटेशदयिता, तस्याः सम्बोधनं श्रीवेङ्कटेशदयिते इति। तव सुप्रभातम् इति अत्र लक्ष्म्याः सुप्रभातम् उच्यते। अत्र समस्तपदानि बहूनि सन्ति। समस्तजगताम् इत्यत्र समस्तानि जगन्ति, समस्तजगन्ति, तेषां समस्तजगतां। तत्र जगत् इति शब्दः तकारान्त नपुंसकलिङ्गः अस्ति। जगत् जगति जगन्ति, पुनः द्वितीयायामपि जगत् जगति जगन्ति, ततः परं जगता जगद्भ्यां जगद्भिः। तकारान्तशब्दस्य पुंलिङ्गशब्दस्य यथा रूपाणि तथैव अग्रे भवन्ति। समस्तानि जगन्ति समस्तजगन्ति, तत्र कर्मधारय समासः, तेषां समस्तजगताम् इति षष्ठीविभक्तौ बहुवचनान्तं रूपमेतत्। एवञ्च समस्तजगतां हे मातः, पुनः मधुकैटभारेः वक्षोविहारिणि। मधुकैटभारेः इत्यत्र विग्रहवाक्यं मधुश्च कैटभश्च मधुकैटभौ इति आदौ तत्र इतरेतरद्वन्द्वसमासः करणीयः। मधुकैटभयोः अरिः मधुकैटभारिः इति तत्पुरुषसमासः कर्तव्यः। तस्य मधुकैटभारेः इति अत्र षष्ठीविभक्तौ एकवचने अस्ति एतत् पदम्। मधुकैटभारेः इत्युक्ते विष्णोः वक्षोविहारिणि, वक्षसि विहरति इति वक्षोविहारिणी। वक्षोविहारिन् इति तत्र आदौ वक्षसि विहरति इति वक्षोविहारी इति पुंलिङ्गशब्द, पुंलिङ्गरूपं। स्त्रीलिङ्गे वक्षोविहारिणी इति।
वस्तुतः अत्र वक्षसि विहरति तदस्याः शीलम् इति एतावद् वक्तव्यं विग्रहवाक्ये। किमर्थम् इत्युक्ते तत्र समस्तपदस्य अर्थः भवति वक्षसि विहरणमेव यस्याः शीलम् इत्युक्ते यस्याः स्वभावः इत्युक्ते कदाचित् तत्र भवति इति न। अत्र निनि इति प्रत्ययः अस्ति वक्षोविहारिणी इत्यत्र अथवा वक्षोविहारी इत्यत्र निनि इति प्रत्ययः अस्ति। निनि प्रत्ययः ताच्छील्ये भवति। ताच्छील्यम् इत्युक्ते तत् यस्य शीलं तत् यस्य स्वभावः इत्युक्ते सा क्रिया तेन कदाचित् क्रियते इति न, सर्वदापि क्रियते, स्वभावेन क्रियते। यथा इदानीम् उष्णभोजी इत्यस्ति, उष्णं भुङ्क्ते तदस्य शीलम् इति उष्णभोजी इत्युक्ते कदाचित् उष्णं भुङ्क्ते इति न, सर्वदा सः उष्णमेव भोक्तुम् इच्छति, उष्णमेव भुङ्क्ते च। तथैव उष्णपायी इति स्यात्, यदि पिबति इत्यस्मात् णिनि प्रत्ययः योजनीयः, उष्णपायी इति इत्युक्ते उष्णमेव पिबति इति। यत्किमपि जलं वा भवतु, दुग्धं वा भवतु, चायं वा भवतु, यत्किमपि भवतु उष्णमेव पातुम् इच्छति सः, सर्वदा उष्णमेव पिबति, तादृशः चेत् उष्णपायी उष्णभोजी इति। तद्वदेव अत्र वक्षो विहारिणी इत्युक्ते वक्षसि विहर्तुं शीलम् अस्याः अथवा वक्षसि विहरति तदस्याः शीलम् इति वा वयं विग्रहवाक्यं वक्तुं शक्नुमः। तस्मिन् अर्थे वक्षो विहारिणी इति। एवञ्च तस्याः सम्बोधनं वक्षो विहारिणी इति। सम्बोधनम् इति कारणेन अत्र ह्रस्वः। प्रथमान्तरूपं तु वक्षो विहारिणी इति ईकारान्तम्। मनोहरदिव्यमूर्ते तदुक्तवान् श्रीस्वामिनि श्रितजनप्रियदानशीले। अत्रापि श्रितजनप्रियदानशील इति पञ्चपदानि सन्ति। अत्र पञ्चापि पदानि अक्षरद्वयात्मकानि, अतः तत्र एतस्मिन् समस्तपदे केवलं 10 अक्षराणि सन्ति, किन्तु 10 अक्षराणि सन्ति किन्तु 5 पदानि सन्ति। सर्वाणि पदानि अक्षरद्वयात्मकानि एव सन्ति अत्र। श्रिताः ये जनाः अथवा श्रिताश्च ते जनाश्च श्रितजनाः इति तत्रादौ कर्मधारयसमासः कर्तव्यः। श्रितजनानां प्रियं श्रितजनप्रियम् इति तत्र षष्ठी तत्पुरुषसमासः कर्तव्यः। श्रितजनप्रियस्य दानं श्रितजनप्रियदानम् इति तत्र षष्ठी तत्पुरुषसमासः करणीयः। श्रितजनप्रियदानं शीलं यस्याः सा श्रितजनप्रियदानशीला इति बहुव्रीहिसमासः। तस्याः सम्बोधनं श्रितजनप्रियदानशीले। अत्र शीलम् इत्यस्य स्वभावः इत्यर्थः। अनन्तरं श्रीवेङ्कटेशदयिते तव सुप्रभातम् तु स्पष्टम् इत्येतानि समस्तपदानि अत्र सन्ति। अनन्तरं तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते
वृषशैलनाथ दयिते दयानिधे। अत्र पुनः लक्ष्म्याः एव अत्र स्तुतिः क्रियते। हे अरविन्दलोचने तव सुप्रभातम्। अत्र अरविन्दलोचने इति एकं पदम्, प्रसन्नमुखचन्द्रमण्डले इति अपरं पदम्, विधिशङ्करेन्द्रवनिताभिः अर्चिते इति एकः भागः। एकं पदं न, पदद्वयमस्ति तत्र, तावान् एकः भागः। वृषशैलनाथदयिते तावत् एकं पदं, दयानिधे अपरं पदम्। एवम् एतावन्ति पदानि अत्र सन्ति। अत्र तु विशेषणान्येव सन्ति एतानि इति कारणेन तत्र अन्वये कोऽपि क्लेशः नास्ति। तव सुप्रभातं भवतु इति तत्र मुख्यभागः। कस्याः इति तत्र इदानीं तस्याः विभिन्नैः शब्दैः सम्बोधनं क्रियते। अरविन्दलोचने, अरविन्दलोचना इति अत्र प्रथमान्तं रूपं, तस्याः सम्बोधनम् अरविन्दलोचने इति। अरविन्दे इव लोचने यस्याः सा अरविन्दलोचना। अरविन्दे इव लोचने यस्याः सा अरविन्दलोचना इति बहुव्रीहिः समासः। तस्याः सम्बोधनम् अरविन्दलोचने इति। इत्युक्ते कमलमिव, अरविन्दम् इत्युक्ते कमलं, कमलमिव यस्याः नेत्रे स्तः सा अरविन्दलोचना। पुनः प्रसन्नमुखचन्द्रमण्डले, प्रसन्नञ्च तत् मुखचन्द्रमण्डलञ्च। तत्र मुखचन्द्रमण्डलम् इत्यत्र एकः समासः भवति। अथवा प्रसन्नं यत् मुखं प्रसन्नमुखं, तत्र आदौ वयं समासं कर्तुं शक्नुमः। प्रसन्नञ्च तत् मुखञ्च प्रसन्नमुखं, तत्र कर्मधारय समासः। प्रसन्नमुखं चन्द्रमण्डलम् इव, तत्र चन्द्रमण्डलम् इत्यत्र पुनः अस्माभिः पृथक् समास इत्युक्ते विग्रहवाक्यं पृथक् वक्तव्यं। चन्द्रस्य मण्डलं चन्द्रमण्डलम् इति। इत्युक्ते आदौ प्रसन्नञ्च तत् मुखञ्च प्रसन्नमुखम् इति कर्मधारय समासं कृत्वा चन्द्रस्य मण्डलं चन्द्रमण्डलम् इति तत्र षष्ठी तत्पुरुषसमासं कृत्वा इदानीम् एतयोः द्वयोः पदयोः समासः करणीयः, बहुव्रीहिसमासः। प्रसन्नमुखं चन्द्रमण्डलम् इव, क्षम्यतां तत्र तु बहुव्रीहिसमासः न। मुखचन्द्रमण्डले सुप्रभातं भवतु इत्येवम् अन्वयं कर्तुं शक्नुमः। तत्र बहुव्रीहिसमासः भवितुम् अर्हति वा इति एकवारं चिन्तयामि। यदि बहुव्रीहिसमासः न भवति तर्हि तत्र मुखचन्द्रमण्डलम् इति स्वीकृत्य तस्य सप्तम्यन्तं रूपम् इति स्वीकरणीयम्। बहुव्रीहिसमासः भवितुम् अर्हति चेदेव मुखचन्द्रमण्डला इति एवम् आकारान्तं रूपं प्राप्यते। तदानीं तस्याः सम्बोधनम् इति वक्तुं शक्नुमः। अन्यथा मुखचन्द्रमण्डलम् इत्युक्ते तस्याः मुखचन्द्रमण्डले
इत्युक्ते चन्द्रमण्डलम् इव तस्याः मुखमस्ति, तस्मिन् मुखे इति तात्पर्यं भवति। तदा तस्मिन् मुखे सुप्रभातं भवतु इति एवमन्वयः करणीयः भवति। किन्तु अन्यत् सर्वमपि तस्याः विशेषणमस्ति इति कारणेन एतदेकम् अन्यत् पदम् इति स्वीकर्तुं किञ्चित् कष्टम्। अतः तत्र बहुव्रीहिसमासः कर्तुं शक्यते वा इति पश्यन्नस्मि। बहुव्रीहिसमासः कर्तव्यः चेत् एवमेव कर्तव्यं, प्रसन्नमुखम्, अथवा एवं कर्तुं शक्यते, मुखं चन्द्रमण्डलम् इव मुखचन्द्रमण्डलम् इति आदौ तत्र समासः करणीयः अस्माभिः। मुखं चन्द्रमण्डलम् इव मुखचन्द्रमण्डलम्। पूर्वं यथा अस्माभिः नरशार्दूलः इत्यत्र समासः कृतः, कर्मधारयसमासः कृतः, तथा अत्रापि उपमानोत्तरपदकर्मधारयः करणीयः। चन्द्रस्य मण्डलं चन्द्रमण्डलं, तत्र षष्ठीतत्पुरुषसमासः। मुखं चन्द्रमण्डलम् इव मुखचन्द्रमण्डलम् इत्यत्र कर्मधारयसमासः, उपमानोत्तरपदकर्मधारयसमासः। इदानीं प्रसन्नं मुखचन्द्रमण्डलं यस्याः सा प्रसन्नमुखचन्द्रमण्डला इत्येवं बहुव्रीहिसमासः कर्तुं शक्यते। इदानीं लक्ष्म्याः एव विशेषणं भवति, मुखस्य विशेषणं न, इदानीं साक्षात् लक्ष्म्याः एव विशेषणं भवति। इत्युक्ते यस्याः मुखचन्द्रमण्डलं प्रसन्नम् अस्ति सा प्रसन्नमुखचन्द्रमण्डला। तस्याः सम्बोधनम् इदानीम् इत्युक्ते यावत्पर्यन्तं समस्तपदं बहुव्रीहिसमासेन समस्तं न भवति तावत्पर्यन्तं मुखचन्द्रमण्डला इति आकारान्तं रूपं वयं प्राप्तुं न शक्नुमः। अतः मया तत्र चिन्तितम्। अस्तु, विधिशङ्करेन्द्रवनिताभिरर्चिते। विधिः इत्युक्ते ब्रह्मा, शङ्करः शिवः, इन्द्रः देवेन्द्रः। एतेषां वनिताभिः इत्युक्ते एतेषां पत्नीभिः, ब्रह्मणः पत्नी सरस्वती, तया अर्चिता अस्ति लक्ष्मीः। तथैव शङ्करस्य पत्नी पार्वती, तयापि अर्चिता। इन्द्रस्य पत्नी शचीदेवी, तयापि अर्चिता अस्ति। एवञ्च विधेः शङ्करस्य इन्द्रस्य च पत्नीभिः अर्चिता एषा लक्ष्मीः। तस्याः सम्बोधनम् इत्युक्ते अर्चिते इति तत्र पृथगेव पदम्, अत्र समासः नास्ति। इत्युक्ते वनिताभिः इति पर्यन्तम् एकं पदं, विधिशङ्करेन्द्रवनिताभिः इति एकं पदम्, अर्चिते इति पृथक् पदम्। तत्र विग्रहवाक्यम् एवं भवति, विधिश्च शङ्करश्च इन्द्रश्च विधिशङ्करेन्द्राः। विधिश्च शङ्करश्च इन्द्रश्च विधिशङ्करेन्द्राः इति तत्र इतरेतरद्वन्द्वसमासः कर्तव्यः। विधिशङ्करेन्द्राणां वनिताः विधिशङ्करेन्द्रवनिताः इति तत्र षष्ठीतत्पुरुषसमासः। विधिशङ्करेन्द्रवनिताभिः तत्र तु अस्माभिः तृतीयान्तं रूपं स्वीकरणीयं तावदेव, अग्रे कोऽपि समासः नास्ति। विधिशङ्करेन्द्रवनिताभिः अर्चिता,
तस्याः सम्बोधनम् अर्चिते इति। वृषशीलनाथ दयिते, वृषशैलनाथः, वृषशैलनाथः इति अत्र विष्णोः सम्बोधनमेव, विष्णुसम्बोधनं न, विष्णुमुद्दिश्य वृषशैलनाथः इति। तस्य दयिता इत्युक्ते तस्य प्रियतमा। तत्र पूर्वं वेङ्कटेशदयिते इति यथा गतं तथा अत्र वृषशैलनाथदयिते इति। वृषशैलनाथस्य दयिता वृषशैलनाथदयिता, तस्याः सम्बोधनं वृषशैलनाथदयिते इति। दयानिधे, दयायाः निधिः दयानिधिः, तस्याः सम्बोधनं दयानिधे इति। किन्तु अत्र दयानिधिः इति शब्दः पुंलिङ्गे अस्ति, न तु स्त्रीलिङ्गे। अत्र अन्यानि सर्वाणि विशेषणानि स्त्रीलिङ्गे सन्ति, किन्तु दयानिधे इति पदं पुंलिङ्गे अस्ति। किमर्थम् इत्युक्ते दयानिधिः इति नियतलिङ्गशब्दः, अन्ते निधिः इति शब्दः अस्ति खलु, निधिः इति पुंलिङ्गशब्दः भवति, अतः दयानिधिः इत्यत्रापि तत्पुरुषसमासः अस्ति। दयायाः निधिः दयानिधिः इति। तत्पुरुषसमासे उत्तरपदार्थः प्रधानः, तेन कारणेन उत्तरपदमपि प्रधानम्। लिङ्गं किं भवति? द्वन्द्वसमासे तत्पुरुषसमासे च उत्तरपदस्य लिङ्गमेव समस्तपदस्यापि भवति। अतः दयानिधिः इति पुंलिङ्गशब्दः। नियतलिङ्गशब्दः इति कारणेन लक्ष्म्याः विशेषणं भवितुमर्हति। तत्र लक्ष्मीः स्त्री चेदपि तस्य विशेषणत्वेन यत् पदं प्रयुक्तं तत् पदं नियतलिङ्गम् इति कारणेन, नियतलिङ्गम् इत्युक्ते तस्य लिङ्गं निर्दिष्टम्। इदानीम् एतावत्पर्यन्तं वयं यद्यत् पदं प्राप्तवन्तः, इतः पूर्वं यानि पदानि प्रयुक्तानि, अरविन्दलोचने इत्यस्ति। अत्र अरविन्दलोचन शब्दः विशेष्यनिघ्नः अस्ति। अत्र बहुव्रीहिसमासः, यदि तत् कस्यचित् पुरुषस्य विशेषणं स्यात् तर्हि अरविन्दलोचनः इति पुंलिङ्गे स्यात्। यदि नपुंसकलिङ्गशब्दस्य कस्यचित् विशेषणरूपेण प्रयुज्यते तर्हि अरविन्दलोचनम् इति स्यात्। तथैव स्त्रियः विशेषणं चेत् अरविन्दलोचना इति स्यात्। अत्र अन्यानि सर्वाण्यपि पदानि तादृशान्येव। प्रसन्नमुखचन्द्रमण्डला इत्यपि, प्रसन्नमुखचन्द्रमण्डला इति अत्रापि बहुव्रीहिसमासः कृतः, अतः विशेष्यनिघ्नशब्दः एषः। प्रसन्नमुखचन्द्रमण्डलः भवितुमर्हति पुरुषस्य विशेषणं चेत्, प्रसन्नमुखचन्द्रमण्डलम् इत्यपि भवितुमर्हति कस्यचित् नपुंसकलिङ्गशब्दस्य विशेषणत्वेन प्रयुक्तं चेत्। अर्चिता इति शब्दः, दयिता इति शब्दः, दयितः दयिता दयितं त्रिष्वपि लिङ्गेषु भवति। अर्चितः अर्चिता अर्चितं त्रिष्वपि लिङ्गेषु भवति। किन्तु दयानिधिः इति शब्दः नियतलिङ्गः। किमर्थं? निधिः इति शब्दः नियतलिङ्गः, अपि च अत्र तत्पुरुषसमासः अस्ति। उत्तरपदस्य लिङ्गमेव समस्तपदस्यापि भवति। नियतलिङ्गशब्दः इति कारणेन यस्य कस्यापि विशेषणत्वेन प्रयुक्तं भवतु, दयानिधिः इति नपुंसकलिङ्गे एव भवति। एवञ्च दयानिधे इति तस्य सम्बोधनं क्रियते, तस्याः सम्बोधनं क्रियते, न तु तस्य। अनन्तरम् अत्र्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्। अत्र इदानीं विष्णोः एव सुप्रभातम् उच्यते। सः कीदृशः इति चेत् अत्र्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगम् अर्चयितुं प्रपन्नाः। हे शेषाद्रिशेखर विभो इति तस्य सम्बोधनं कृत्वा अत्र उच्यते।
अत्र्यादि सप्त ऋषयः सन्ध्यां समुपास्य मनोहराणि आकाशसिन्धुकमलानि आदाय पादयुगम् अर्चयितुं प्रपन्नाः इति वाक्यम्। एतावदेकं वाक्यम् अस्ति। अत्र्यादि सप्त ऋषयः, अत्र्यादयः ये सप्त ऋषयः सन्ति, अत्रिः, अंगिराः, भृगुः, वसिष्ठः, विश्वामित्रः इत्येवम् आहत्य अष्ट न सप्त, सप्त ये ऋषयः सन्ति ते अत्र्यादि सप्त ऋषयः सन्ध्याम् उपास्य, सन्ध्यावन्दनं कृत्वा, का सन्ध्या इति चेत् प्रातः सन्ध्या, इदानीं सुप्रभातम् उच्यते खलु, अतः प्रातः सन्ध्यां समुपास्य, सन्ध्या तु सूर्योदयात्, वस्तुतः सन्ध्यावन्दनं सूर्योदयात् पूर्वमेव करणीयम् इत्यस्ति, अतः सन्ध्यां समुपास्य इत्युक्ते तत् सूर्योदयात् प्रागेव। सन्ध्यां समुपास्य मनोहराणि आकाशसिन्धुकमलानि आदाय, आदाय इत्युक्ते स्वीकृत्य, कानि स्वीकृत्य, आकाशसिन्धु मनोहराणि आकाशसिन्धुकमलानि, आकाशसिन्धु इत्युक्ते स्वर्गङ्गा इत्युक्ते तत्र स्वर्गे प्रवहन्ती गंगा, गंगा त्रिपथगामिनी इत्युच्यते खलु, स्वर्गेऽपि प्रवहति, भूमौ अपि प्रवहति, पातालेऽपि प्रवहति। तत्र स्वर्गे प्रवहन्ती या गंगा अस्ति मन्दाकिनी इत्यपि उच्यते। तत्र उत्पन्नानि यानि कमलानि तान्येव आकाशसिन्धुकमलानि। तत्र सिन्धुः इति शब्दस्य नदी इत्यर्थः। आकाशस्य सिन्धुः आकाशसिन्धुः इत्युक्ते तत्र आकाशसिन्धुः इति गङ्गामुद्दिश्य एव उच्यते। आकाशसिन्धौ, आकाशगङ्गायाम् उत्पन्नानि यानि कमलानि तानि आकाशसिन्धुकमलानि। सिन्धुः इति शब्दः नदी इत्यस्मिन् अर्थेऽपि अस्ति, समुद्रः इत्यस्मिन् अर्थेऽपि अस्ति। नदी इत्यस्मिन् अर्थे स्त्रीलिङ्गे भवति, समुद्रः इत्यस्मिन् अर्थे पुल्लिङ्गे भवति। अत्र तु नदी इत्यस्मिन् अर्थे सिन्धुशब्दः प्रयुक्तः इति कारणेन एतत् स्त्रीलिङ्गपदम्। एवञ्च आकाशसिन्धुकमलानि, आकाशसिन्धौ उत्पन्नानि कमलानि। विग्रहवाक्यं वक्तव्यं चेत् आकाशसिन्धोः कमलानि इति वक्तव्यम्। षष्ठी तत्पुरुषसमासः एव करणीयः। कमलानि तानि कीदृशानि, मनोहराणि, तानि आदाय, तानि स्वीकृत्य पादयुगम् अर्चयितुं प्रपन्नाः। पादयुगम् अर्चयितुं, पादयुगम् इत्युक्ते पादद्वयम् इति, युगम् इत्युक्ते द्वयोः समूहः युगम् इत्युच्यते। एवञ्च पादयुगम् इत्युक्ते पादद्वयम्, अर्चयितुं प्रपन्नाः। प्रपन्नाः इत्युक्ते भक्त्या नताः, भक्त्या अवनताः इत्यर्थः। प्रपद्यन्ते, प्रपत्तिः, प्रपत्तिः इत्युक्ते शरणागतिः इति। तत्र श्रीवैष्णवसम्प्रदाये यत् प्रसिद्धमस्ति प्रपत्तिः इति। इत्युक्ते भक्त्या शरणागतिः। एवं प्रपन्नाः इत्युक्ते भक्त्या शरणागताः ये सप्तऋषयः। एवं सप्तऋषयः इदानीं सन्ध्यावन्दनं सर्वं समाप्य स्वर्गङ्गायाम् उत्पन्नानि कमलानि स्वीकृत्य भवतः पादयुगम् अर्चयितुं ते सिद्धाः सन्ति, ते शरणागताः सन्ति, उपस्थिताः सन्ति। अतः त्वम् उत्तिष्ठ इति अत्र भक्तः तं प्रार्थयते। अतः हे शेषाद्रिशेखर विभो तव सुप्रभातम्। तव सुप्रभातम् इत्युक्ते तव शुभं प्रभातं, शोभनं प्रभातं, तव प्रभातं शोभनं भवतु, उत्तिष्ठ इति तम् उद्दिश्य वदति।
अत्र तु विशेषणानि अधिकानि न सन्ति, केवलं सम्पूर्णम् एकं वाक्यमस्ति, अतः सरलमेव अस्ति। अग्रिमश्लोकः पञ्चाननाब्ज भवषण्मुख वासवाद्याः त्रैविक्रमादिचरितं विबुधाः स्तुवन्ति, भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखर विभो तव सुप्रभातम्। किञ्चित् दीर्घमस्ति, अतः एतद्वयम् अग्रिमकक्षायामेव पठितुं शक्नुमः। अस्तु, अत्र एतेषु कोऽपि सन्देहः अस्ति चेत् पृच्छन्तु। अत्र शेषाद्रिशेखरः इत्युक्ते शेषाद्रिः इत्युक्ते शेषाचलः। तं शेषाचलं यः भूषयति सः शेषाद्रिशेखरः। विभुः इत्युक्ते भगवतः अपरं भगवत्पर्यायवाचकं पदं विभुः इति, तस्य सम्बोधनं विभो इति। एवञ्च शेषाद्रिशेखर विभो तव सुप्रभातम् इति तत्र। एतावत्पर्यन्तं कोऽपि सन्देहः अस्ति चेत् कृपया प्रष्टुमर्हन्ति। महोदय, वृषशैलनाथ अर्थं वृषशैलनाथ। वृषशैलनाथ, वृषशैलः इत्युक्ते वृषभाचलः। वृषभाचलः इति किमुद्दिश्य वदन्ति? एतत् सर्वं प्रायः तत्र तिरुपतौ विद्यमानाः शैलाः इति मन्येऽहम्। एवं खलु? ओके, शेषाचलः, वृषभाचलः इत्येवं प्रायः तत्रत्याः एते सर्वे तत्रत्याः शैलाः। अहं तेषां शैलानां विषये तथा स्पष्टरूपेण न जानामि, किन्तु चिन्तयामि तत्रत्याः शैलाः एते सर्वे। अस्तु अस्तु। वृषशैलस्य नाथः इत्युक्ते तत्र यः देवः अस्ति स एव वृषशैलस्य नाथः भवति, स्वामी भवति इति, स एव अर्थः तत्र। महोदय, एकः प्रश्नः। तत्र प्रथमे श्लोके कौसल्या सुप्रजा अस्ति इति अपि स्वीकर्तुं शक्नुमः वा? यथा भवदृशं पुत्रं प्राप्य सा सुप्रजा अस्ति, अतः सा सुप्रजा इति वक्तुं न शक्यते। तत्र सुप्रजा इत्युक्ते उत्तमा प्रजा इत्यर्थः। अत्र प्रजा इति शब्दस्य प्रजा इति शब्दस्य तत्र पुत्रः इत्यर्थः। इत्युक्ते भवती प्रजा इति शब्दं सिटिजन् इत्यस्मिन् अर्थे स्वीकरोति। आमाम्, अस्तु। सिटिजन् इत्यस्मिन् अर्थे प्रजा शब्दः वस्तुतः बहुवचने एव प्रयुज्यते। सुप्रजाः इति। तथा च तत्र तात्पर्यमपि तादृशं न। इत्युक्ते कौसल्या सुप्रजा इति शब्देन सः अर्थोऽपि प्राप्तुं न शक्यते। कौसल्या सुप्रजा इत्यस्य कौसल्यायाः सुप्रजा इत्येव अस्माभिः विग्रहवाक्यं करणीयं भवति। अपरं च दयानिधिः इव अन्यः अन्ये शब्दाः सन्ति वा? नियतलिङ्गशब्दाः यथा अत्र दयानिधिः इति नियतलिङ्गशब्दः इति कथं ज्ञायते इत्युक्ते प्रथमं तावत् निधिः इति शब्दः पुल्लिङ्गशब्दः, सः नियतलिङ्गशब्दः इति प्रथमः अंशः। पुनः दयानिधिः इत्यत्र तत्पुरुषसमासः कृतः। दयायाः निधिः दयानिधिः इति। तत्पुरुषसमासे सर्वदापि परवल्लिङ्गमेव भवति। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति नियमः। परवल्लिङ्गम् इत्युक्ते उत्तरपदस्य यत् लिङ्गं
इत्युक्ते समस्तपदस्य लिङ्गव्यवस्था उत्तरपदस्य लिङ्गवत्। इत्युक्ते उत्तरपदं यदि पुंलिङ्गं तर्हि समस्तपदमपि पुंलिङ्गम्, उत्तरपदं यदि स्त्रीलिङ्गं तर्हि समस्तपदमपि स्त्रीलिङ्गम्, उत्तरपदं यदि नपुंसकलिङ्गं तर्हि समस्तपदमपि नपुंसकलिङ्गम्, उत्तरपदं यदि विशेष्यनिघ्नं तर्हि समस्तपदमपि विशेष्यनिघ्नम्। अतः उत्तरपदस्य लिङ्गव्यवस्था या अस्ति सा एव लिङ्गव्यवस्था समस्तपदस्यापि भवति इत्यर्थः तस्य नियमस्य। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः, एतत् तत्पुरुषसमासे द्वन्द्वसमासे च समासद्वये एवं भवति। अतः अत्रापि इदानीं तत्पुरुषसमासः अस्ति इति कारणेन निधिः इति शब्दस्य यत् लिङ्गं तदेव समस्तपदस्यापि भवेत्। अस्तु महोदय। निधिः इति शब्दः नियतपुंलिङ्गशब्दः, पुंलिङ्गे एव भवति। अतः दयानिधिः इत्यपि पुंलिङ्गे भवति। दयानिधिः इति लक्ष्म्याः विशेषणमेव अत्र भवितुमर्हति, तथापि लक्ष्म्याः विशेषणम् इति कृत्वा एतत् दयानिधिः इति पदं स्त्रीलिङ्गे भवेत् इति नास्ति। यतोहि विशेष्यविशेषणयोः समानलिङ्गत्वं, विशेष्यस्य यत् लिङ्गं तदेव लिङ्गं विशेषणस्यापि भवेत् इति नियमः कुत्र भवति इत्युक्ते विशेषणरूपेण वयं विशेष्यनिघ्नशब्दं प्रयुञ्ज्महे चेदेव। विशेषणरूपेण नियतलिङ्गशब्दं यदि वयं प्रयुञ्ज्महे तर्हि समानलिङ्गत्वं न भवति तत्र। केवलं वचनं विभक्तिश्च समाना भवति, वचनं समानं भवति, विभक्तिरपि समाना भवति, न तु लिङ्गम्। इदानीं तत्र पश्यन्तु, वृषशैलनाथदयिते इति अस्ति। वृषशैलनाथदयिता इति पदम् अत्रापि तत्पुरुषसमासः एव, अत्र बहुव्रीहिसमासः नास्ति, तत्पुरुषसमासः एव। किन्तु अत्र वृषशैलनाथदयिता इति पदं विशेष्यनिघ्नमस्ति, इत्युक्ते त्रिष्वपि लिङ्गेषु यस्य विशेषणत्वेन प्रयुज्यते तस्य लिङ्गं प्राप्नोति। तत् कथम् इति चेत् उत्तरपदम् अत्र दयितशब्दः अत्र उत्तरपदमस्ति। दयितशब्दः विशेष्यनिघ्नः अस्ति, अतः उत्तरपदस्य लिङ्गव्यवस्था या अस्ति सा एव लिङ्गव्यवस्था समस्तपदस्यापि तत्पुरुषसमासे। इत्युक्ते उत्तरपदं यदि विशेष्यनिघ्नमस्ति तर्हि समस्तपदमपि विशेष्यनिघ्नम्। अत्र दयिता, दयितः, दयितम् इति एषः शब्दः विशेष्यनिघ्नः इति कारणेन वृषशैलनाथदयिता इति शब्दोऽपि विशेष्यनिघ्नः, त्रिष्वपि लिङ्गेषु भवति। अत्र स्त्रियाः विशेषणम् इति कारणेन स्त्रीलिङ्गे प्रयुक्तम्। अस्तु महोदय, इदानीम् अवगतं। बहु धन्यवादः। अन्यत् अन्यः कोऽपि प्रश्नः अस्ति वा? नास्ति महोदय। अस्तु, तर्हि अत्र समापयामः। शान्तिमन्त्रम् उक्त्वा समापयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु
मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, शुभरात्रिः सर्वेभ्यः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः महोदय। स्वागतं, शुभरात्रिः।